अथ द्वादशोऽध्यायः श्री सद्गुरुरुवाच श्रुतिस्मृतिपुराणानां सारभूतमिदं कलौ श्रीमद्भागवतं शास्त्रं व्यासपुत्रेण कीर्तितं किं वृथान्यैः पुराणैस्तु बुद्धिमोहविधायकैः एकं भागवतं शास्त्रं तत्त्वज्ञानप्रदायकम् अलं भागवतं शास्त्रं वेत्तुं भगवतो गुणान् गुणान् भागवतानां च वेत्तुं वैष्णवसंहिता गुणान् भागवतानां च वेत्तुं वैष्णवसंहिता रामायणं भारतं च पुराणानि इतराणि च श्रीमद्भागवते शास्त्रे वर्तन्ते व्यक्तमेव हि कलिगानोषितं शास्त्रं श्रीमद्भागवतं परं कथयन् कृष्णभक्तिं च स्थापयेद् भुवि वैष्णवः स्वयं प्रकाशयोगीति कश्चिदसिर्यतीश्वरः बाल्याप्रभृति गोविन्दे प्रह्लाद इव भक्तिमान् पठित्वा सर्वशास्त्राणि विचार्य च पुनः पुनः आददे श्रीभागवतं भक्तिज्ञानविरक्तिदं श्रीभागवतसप्ताहं कर्तुमिच्छन् महामतिः सर्वत्र भारते देशे नैषद्गार्हस्थ्यमाश्रमम् दारपुत्रादिसम्बन्धं समेने प्रतिबन्धकं तथापि पितृनिर्देशात् प्रापगार्हस्थ्यमाश्रमम् अचिरेणैव कालेन तत्पत्री च दिवं गता ततः सञ्जात वैराग्यो गृहास च विनिर्ययौ अवधूतस्थितिं प्राप्तो जडोन्मत्तपिशाचवत् परिवव्राजलोकेऽस्मिन् विंशे वयसि निर्भरः तं दृष्ट्वा तु महात्मानं युवानञ्च दिगम्बरं ब्राह्मणः प्रार्थयामासुः विधातुं वस्त्रधारणम् ब्राह्मणावूचुः भगवन् भवतो लोके नास्ति भेदो न संशयः व्यासपुत्र इव स्वामिन् चरसि अद्वैतभावनः लोके प्रज्ञामपि प्राप्य कृपया भक्तिनिष्ठया श्रीमद्भागवतं वक्तुम् इच्छस्यस्माकमप्युः आत्मा रामाश्च मुनयो निर्ग्रन्थाप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगुणो हरिः एवम् अक्षरनिष्ठोऽपि भवान् भेदविवर्जितः वक्तुमिच्छति योगीन्द्र श्रीमद्भागवतं च नः स्त्रीणां च बालकानां च वक्तुं भागवतं परं यदिच्छसि महायोगिन् कुरु त्वं वस्त्रधारणम् स्त्रियो बालाश्च सर्वेऽपि त्वां दृष्ट्वा वस्त्रधारिणं निर्लज्जाः शृणुयुर्नूनं श्रीमद्भागवतं यते श्रीसद्गुरुर्वाच एवं सम्प्रार्थितो ज्ञानी श्रीमद्भागवतप्रियः दधौ काषाय वस्त्रं च दण्डं नियमपूर्वकं प्रसन्नवदनं शान्तं काषायाम्बरधारिणम् ऊर्ध्वपुण्ड्रधरं धीरं जितकामं जितेन्द्रियं वृत्तिं माधुकरीं नित्यं कुर्वन्तं दण्डधारिणं श्रीमद्भागवतग्रन्थ सप्ताहमखकारिणं तं यतीन्द्रम् उपाश्रित्य बहवो भाग्यशालिनः बभूवुः कृष्णभक्ताश्च कलौ दोषविवर्जिताः एवं परिव्रजं लोके श्रीभागवत तत्परः भक्तिं प्रकाशयामास प्रह्लादवरदे कलौ श्रीनृसिंहचतुर्दश्यां नृसिंहध्यानतत्परः स्वयं प्रकाशयोगीन्द्रः श्रीनृसिंहपदं गतः स्वयं प्रकाशचरितं यः पठेत् श्रद्धया नरः श्रीमद्भागवते शास्त्रे परां
प्रीतिम अवाप्नुयात्। श्री हरे नमः, श्री हरे नमः, श्री हरे नमः। गोपिका जीवन स्मरणं गोविंदा गोविंदा। इति श्री श्री कृष्ण प्रेमी महाप्रभु विरचितायां श्री वैष्णव संहितायां दशम भागे श्री स्वयं प्रकाश योगेन्द्र चरितं नाम द्वादशोऽध्यायः। जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।